क्वचिदततपनोभरागकाले पुरिनिददत्कृतवर्मकामसूनु यदुकुलमखिलावृतक्षुतीर्थं समुपगतोऽसि समन्तपञ्चकाख्यं बहुतरजनताहिताय तत्र त्वमपि पुनन्विनिमज्यतीर्थतोऽयं द्विजगणपरिमुक्तवित्तराशिः सममिलताः कुरु पाण्डवादिमित्रैः तव खलु दयिता जनैः समेता द्रुपदसुता त्वयि गाढभक्तिभारा तदुदितभवदाकृतिप्रकारैरतिमुमुदे सममन्यभामिनीभिः तदनुज भगवन्निरीक्ष्य गोपाने अतिकुतुकादुपगम्यमानयित्वा चिरतरविरहातुराङ्गरेखाः पशुपवधूः सरसं त्वमन्वयासीः सपदि च भवदीक्षणोत्सवेन प्रमुषितमानहृदां नितम्बिनीनाम् अतिरसपरिमुक्तकञ्चुलीके परिचयहृद्यतरे कुशे न्यलैषीः रिपुजनकलहैः पुनः पुनर्मे समुपगतैर्यति विलम्बनाभूत् इति कृतपरिरम्भणे त्वयि द्राग् अतिविवशा खलु राधिकानिलील्ये अपगतविरहव्यतास्तदाता रहसि विधाय ददात तत्त्वबोधं परमसुखचिदात्मकोऽहमात्मेति उदयतु वःसुटमेव चेतसीति सुकरसपरिमिश्रितो वियोगः किमपि पुरा भवदुद्धवोपदेशैः समभवदमुतः परन्तु तासां परमसुखैक्यमयी भवद्विचिन्ता मुनिवर निवहैस्तवादपित्रा दुरितशमाय शुभानि पृच्छ्यमानैः त्वयि सति किमिदं शुभान्तरैरित्युहुरुहसतिरवियाजितस्तदासौ सुमहति यजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः यदुजनमहितास्त्रिमासमात्रं भवदनुषङ्गरसं पुरेव भेजुः व्यपगमसमये समेत्य राधां दृढमुपगुह्य निरीक्ष्य वीतखेदां प्रमुदितहृदयः पुरं प्रयातः पवनपुरेश्वर पाहि मां गदेभ्यः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोट्टानिक्कर भगवती अम्मये शरणं नारायण अखिलगुरोर्भगवन् नमस्ते।